श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतः तदितराणि तृणाय मेनेऽस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। अस्मद्गुरुभ्यो नमः, अस्मत्परमगुरुभ्यो नमः, अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः, अस्मद्गुरुपरम्परायै नमो नमः। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखवतो वाङ्मनसयोः। अभूमिर्भूमिर्यो नरजनदुषामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्योस्तदाधिष्ठेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थ प्रकाश्यते। श्रीमद्वेदान्तदीपे तृतीयाध्याये तृतीये पादे षड्विंशम् अधिकरणम् अन्तिमम् अधिकरणम् अस्य पादस्य। अंगेषु यथाश्रयभावः विशिष्टेश्च समाहारात् गुणसाधारण्यश्रुतेश्च न वा तत्सहभावाश्रुतेः दर्शनाच्च इति षट्सूत्रात्मकम् इदं यथाश्रयभावाधिकरणम्। तदादौ अस्य अधिकरणस्य पारायणम्। उद्गीताद्यङ्गाश्रितानाम् उपासनानां पृथक् फलतायाः उद्गीतानङ्गतायाश्च दर्शनात् क्रतुषु उपादान अनियमो दृढ एव। कर्मांगाश्रयाणाम् उद्गीताद्युपासनानां गोदोहनादिवत् अधिकारान्तरत्वेन उपादान अनियमः पूर्वोक्तः संभवति उत न इति संशयः। न संभवति इति पूर्वः पक्षः। उद्गीतमुपासीता इति उपासनविधौ फलान्तर अश्रवणात् उद्गीतसम्बन्धावगत कर्त्वङ्गभाव अविरोधात् एवं विधिवाक्येनैव कर्त्वङ्गभावे अवगते सति यदेव विद्यया करोति श्रद्धया उपनिषदा तदेव वीर्यवत्तरं भवति तेनोभौ कुरुतः इति वर्तमाननिर्देशः न स पापं श्लोकं शृणोति इतिवत् अर्थवादमात्रं स्यात्। राद्धान्तस्तु यदेव विद्यया करोति तदेव वीर्यवत्तरम् इति विद्यायाः क्रतुवीर्यवत्तरत्वं प्रति साक्षात् साधनभावः अवगम्यते। एवं फलसाधनतया अवगता विद्या किमाश्रित्य फलं करोति इत्यपेक्षायाम् ओमित्येतदक्षरमुद्गीतमुपासीता इति उद्गीतमाश्रित्य कुर्यात् इति कृत्वङ्गभूतोद्गीताश्रयत्वमात्रं प्रतीयते। अतः फलान्तरसाधनतया अवगतस्य कृत्वङ्गभावो नोपपद्यते। गोदोहनादितुल्यतया उपादान अनियमः सिद्ध्यत्येव। यस्य पर्णमयी जुहुर्भवति न स पापं श्लोकं शृणोति इत्यत्र तु पर्णतायाः जुहुः सम्बन्धात् प्राक् अपापश्लोकश्रवणं प्रति साक्षात् साधनभावो न श्रूयते। पर्णता संबंधि पुरुष संबंध मात्रं श्रुतं न तु पर्णमयी जुहुः इति श्रुत्यैव प्रथमावगत कर्त्वङ्गभावं न निरुणद्धि इत्यर्थवादमात्रम् इति विशेषः।
सूत्रार्थस्तु अंगेषु उद्गीतादिषु आश्रितानाम् उपासनानां यथाश्रयभावः उद्गीतादिवत् अंगभावः गोदोहनादिवत् तस्मिन् वाक्ये फलसंबंध अश्रवणात् अंगभावः न विरुध्यते इत्यर्थः। शिष्टेश्च शिष्टिः शासनं विधानम् उद्गीतमुपासीता इति विधानाच्च वर्तमान निर्देशावगत फलसंबन्धात् प्रागेव उद्गीतसंबन्धः अवगत इति तदंगभावः न विरुध्यते। अतः उपादान नियमः समाहारात् इतश्च होतृशतनाद्धैवापि दुरुद्गीतमनुसमाहरति इति उद्गीतवेदनहानौ अन्येन समाधानं ब्रुवति श्रुतिः वेदनस्य उपादान नियमं दर्शयति। दुरुद्गीतवेदनहीनमुद्गीतं गुणसाधारण्यश्रुतेश्च इतश्च उपादान नियमः अवगम्यते। प्रणवगुणत्वेनावगतस्य उपासनस्य साधारण्यं श्रूयते तेनेयं त्रयी विद्या वर्तते। ओमित्याश्रवयेत्योमिति शंसत्योमित्युद्गायति इति तेन इति प्रकृतपरामर्शात् तेन इति प्रकृतपरामर्शात् तेनेयन्त्रयी इति प्रकृतपरामर्शात् सोपासनः एव प्रणवः सर्वत्र संचरति। अतः प्रणवसहभावनियमदर्शनात् उपादाननियमो निश्चीयते। न वा तत्सहभाव अश्रुतेः न वा उपादाननियमः तत्सहभाव अश्रुतेः उद्गीताद्यङ्गभावाः कृत्वङ्गभावाः श्रुतेः इत्यर्थः। कृत्वङ्गभावो हि सहभावः। यदेव विद्यया करोति तदेव वीर्यवत्तरम् इति वीर्यवत्तरत्वसाधनतया अवगतायाः विद्यायाः कृत्वङ्गतया विनियोगासम्भवात् तदङ्गभावो हि न श्रूयते। यत्र साक्षात् फलसाधनत्वं प्रतिपाद्यते तत्र फलसाधनत्वं प्रथमं प्रतीयते इति तस्य कृत्वङ्गतया विनियोगो न संभवति इत्यभिप्रायः। दर्शनाच्च एवं विद्ध वै ब्रह्मा यज्ञं यजमानं सर्वांश्च ऋत्विजोऽभिरक्षति इति ब्रह्मणो वेदनेन यज्ञस्य यजमानस्य ऋत्विजां च रक्षणं ब्रुवति अन्येषां वेदनाभावं दर्शयति। तच्च उद्गीतोपासनस्य अनङ्गत्वे सत्येव उपपद्यते। अतश्च उपादाननियमः इति यथाश्रयभावाधिकरणम्। उद्गीतोपासनं प्रणवोपासनं कृत्वङ्गत्वेन रूपेण उद्गीतस्य उपासनम्। अतः अंगोपासनम्। एतादृश उद्गीतादि अंगाश्रितानाम् उपासनानां पृथक् फलतया उद्गीतोपासनम् अंगोपासनम् क्रतोः अंगत्वेन रूपेण उपपाद्यमानम् उद्गीतोपासनं तत्। तत्र क्रतोः पृथक् फलम् उद्गीतस्य पृथक् फलम्।
उद्गीतस्य ब्रह्मसाक्षात्कारः फलम् क्रतोः तु नाम यज्ञस्य काम्यं फलं यज्ञादिकं नाम स्वर्गादिकं किमपि फलम् यदि अंगम इत्यायाति तर्हि अंगस्य अंगिनः यत् फलं तद् अंगस्यापि इति नियमः। यदि उद्गीतम् अंगोपासनं तर्हि क्रतोः अंगत्वात् क्रतोः यत् फलं तदेव अस्य फलम् इति खलु भवेत्। अतः अंगत्वेपि फलविषये तु अनंगत्वम्। यत् उद्गीत अनंगतायाश्च दर्शनात् यत् अंगत्वमपि दृश्यते परन्तु उद्गीतोपासनं साक्षात् फलं यच्छति इति कृत्वा ब्रह्म प्राप्ति रूपं फलं यच्छति इति कृत्वा अनंगतायापि दृश्यते। अतः क्रतुषु उपासना अनियमः। पश्यन्तु तदानीं किं भवति क्रतौ यज्ञे उद्गीतोपासनं नियमेन कर्तव्यमिति न भवति। यदि क्रियते तर्हि तस्य कृते तु फलं किमस्ति ब्रह्मप्राप्तिः। न क्रियते तथापि अंगी यद् वर्तते क्रतुः तस्य कृते यत् फलं स्वर्गादिकं तत्तु प्राप्तमेव भवति। अतः क्रतौ अंगरूपेण विद्यमानस्य अस्य उद्गीतोपासनस्य अनुसन्धानम् उपासनं नियमितं न भवति, अनियमः। यत् अतः अनियमः एतस्य कृत्वङ्गत्वेन रूपेण अनुष्ठाने इति तु साधयति। इदानीं यदि न साध्यते तर्हि अंगिनः यत् फलं तदेव अंगस्यापि इति क्रतोः यत् फलं तदेव उद्गीतोपासनस्यापि फलम् इत्येवं रूपेण स्वर्गादिकमेव फलम् एतस्य इति भवेत्। तत्तु न स्यात्। यद्यपि अंगोपासनं तथापि अस्य कृते तु ब्रह्मप्राप्तिः फलम्। अत एव ब्रह्मविद्यायां गणना उद्गीतोपासनस्य। अतः एतस्य उद्गीतोपासनस्य कृत्वङ्गत्वेन रूपेण अनुसन्धाने नियमो नास्ति, अनियमः विनिश्चितो भवति इति इदानीम् अत्र साधनीयम्। अतः वदति इदानीम् एतद् उद्गीतोपासनं नियमेन कर्तव्यम् उत न, नियमितम् उत न। उपासनस्य उपासकस्य कृते नियमो भवति, क्रतोः कृते अनियमः इति वा? न, क्रतोः अंगत्वेन रूपेण विद्यमान क्रतोः कृते अनियमः भवति। उपासकस्तु उद्गीतोपासनं करोत्येव, तत्कृते तु ब्रह्मप्राप्तिः फलं भवति, तत्र तु सन्देहो नास्ति। क्रतोः कृते उद्गीतोपासनं नियमितं नास्ति, अनियमः तस्य। नियतः इति पूर्वपक्षः, न नियतः सः इति सिद्धान्तः। यत् कर्माङ्गाश्रयाणाम् उद्गीताद्युपासनानां यत् कथमिति चेत् गोदोहनादिवत् इति। यज्ञो भवति, यज्ञे गोक्षीरमपेक्षितं, गोक्षीरं गोदोहनं कृत्वा सम्पादनीयम्। एष एव यजमानः स्वतः गोदोहनमपि कर्तुं शक्नोति, अन्यं कमपि आनाय्य व्यवस्थाप्य तत्र गोदोहनं कर्तुं शक्यते, तत्र तु नियमो नास्ति। गोदोहनं कर्माङ्गं तद् भवेत्, तत्र तु नियमः नास्ति, अंगत्वेन रूपेण अनुसन्धाने। अत एव किं कुर्वन्ति, कुत्रचित् गोदोहनमपि कृत्वा यज्ञानुष्ठानं कुर्वन्ति, केचन तु गोदोहनं न कुर्वन्ति, गोदुग्धं सम्पाद्य यज्ञादिकम् अनुतिष्ठन्ति। अतः गोदोहने नियमो नास्ति। यथा गोदोहने नियमो नास्ति तथा उद्गीतेपि नियमो नास्ति इति सिद्धान्तः।
अतः तद्दर्शयन्ति कर्माङ्गाश्रयाणाम् उद्गीताद्युपासनानां गोदोहनादिवत् अधिकारान्तरत्वेन तत्र गोदोहने अधिकारी अन्यः भवति, उद्गीतोपासनेपि अन्यः भवति, अन्यः कोऽपि कोऽपि वा उपासनं कर्तुं शक्नोति। अङ्गं तत् तस्य उपासनं कर्तव्यम् अधिकारान्तरत्वेन। अधिकारः अन्यस्य कस्यापि भवितुम् अर्हति इति विद्यमानत्वात् सः स्वतः अस्ति चेत् कर्तुं शक्नोति, न चेत् अन्यद्वारा अपि कारयितुं शक्नोति। अतः अधिकारान्तरत्वेन उपादान अनियमः पूर्वोक्तः, उपादाने नियमो नास्ति इति यः पूर्वोक्तः वर्तते सः सम्भवति उत न इति संशयः। न सम्भवति इति पूर्वः पक्षः, उपादान अनियमः सम्भवति इति सिद्धान्तः। उपादाने नियमः अनियमः सम्भवति इति सिद्धान्तः, अनियमः न सम्भवति नाम नियम एव इति पूर्वः पक्षः। किमर्थं वदन्ति ते चेत् उद्गीतमुपासीत इति विधिवाक्यमस्ति, पश्यन्तु। विधिं कदापि लोपं कर्तुं न शक्यते, त्यक्तुं न शक्यते। विधिश्चेत् विहितं कर्तव्यमेव। उद्गीतमुपासीत इति विधिवाक्यस्य श्रवणात् एवञ्च उपासनविधौ फलान्तर अश्रवणात् उद्गीतसम्बन्धावगतकृत्वङ्गभाव अविरोधात् उद्गीतमुपासीत इत्यत्रापि तत्र उपासनविधौ अपि फलान्तरं किमपि न प्रोक्तं, भवन्तः वदन्ति, परन्तु फलान्तरम् उक्तं नास्ति खलु। तर्हि किमभूत्? अङ्गिनः यत् फलं तदेव फलम् इत्यभूत्। अतः फलमपि एतदेव। एवम् उद्गीतसम्बन्धावगत कृत्वङ्गभाव अविरोधात् उद्गीतसम्बन्धावगतः यः क्रतुविशेषः, तादृशक्रतुविशेषस्य कृते तु उद्गीत उपासनं तु अङ्गमेव। अङ्गं भवति चेत् अङ्गभावः तस्मिन् अस्ति, अङ्गभावे विरोधो नास्ति। अङ्गभावे विरोधः कदा भवति? यदा एतस्य कृते फलान्तरं भवति तदानीम् अङ्गत्वम् अस्ति वा न वा इति सन्देहो भवति। तत्र तु फलान्तरं न विहितम्, अतः अविहितत्वात् इदमेव फलम् इति अङ्गीकृत्य तत्र कृत्वङ्गतायां विरोधो नास्ति इत्यभिज्ञायते। अतः इदम् उद्गीतोपासनं क्रतोः अङ्गमेव। अङ्गत्वे सति एतत् अनुष्ठेयमेव। अङ्गं न भवति चेत् अङ्गी न पूर्णं भवति। अङ्गविहीनम् अङ्गी कमपि फलं न प्रापयति। अतः अङ्गानुष्ठानं तु कर्तव्यमेव, तत्र विकल्पो नास्ति, नियमः एव। एवं विधिवाक्येनैव कर्त्वङ्गभावे अवगते, विधिवाक्येनैव क्रतोः उद्गीतोपासनम् अङ्गम् इत्येवं रूपेण स्पष्टरूपेण ज्ञायते। तर्हि इदम् अङ्गम् इति ज्ञात्वैव अनुष्ठेयम्, ज्ञात्वैव करोति तर्हि वीर्यवत्तरं भवति। यद् ज्ञातं तदनुष्ठेयं तदानीमेव तत् प्रबलं भवति। अङ्गानुष्ठानं न करोति, अङ्ग्यनुष्ठानमेव करोति, तदानीं तु प्रबलं न भवति। यदेव विद्यया करोति तदेव वीर्यवत्तरं भवति। यत् विद्यया ज्ञानेन अवगत्य स्पष्टरूपेण इदमेतस्य अङ्गम्, एतदङ्गम् अनुष्ठीयते चेदेव अंगिनः परस्तात् प्रबलं योग्यम् उत्तमम् उत्कृष्टं च फलम् अवाप्तं भवति इति तु ज्ञायते एव। अतः यदेव विद्यया करोति तदेव विद्यया करोति श्रद्धया उपनिषदा तदेव वीर्यवत्तरं भवति। केवलं विद्यया ज्ञानेन इति न, तत्र श्रद्धापि भवेत्। न केवलं श्रद्धा एव, उपनिषदा। उपनिषदा इति चेत् उपसमीपे निषीद्य
गुरोः सान्निध्ये स्थित्वा अनुष्ठेयम् नाम तदीय अनुशासनादिकम् अनुसृत्य अनुष्ठेयम् नाम श्रुतौ विहितक्रमेणैव श्रुतिरेव वेदः एव तस्य समीपे एव एषः वर्तते अतः उपनिषदा इति चेत् उपनिषदुक्तरीत्या श्रुत्युक्तरीत्या श्रुति इतिहास पुराणानि एवञ्च पूर्वाचार्य अनुष्ठित क्रमादिकं च यद्वर्तते तदनुसृत्यैव अनेन अनुष्ठेयं तदानीमेव तत् वीर्यवत्तरं भवति प्रबलं भवति गुणोपधायकं भवति पूर्णरूपेण फलप्रापकं भवति अतः वीर्यवत्तरं भवति अन्ततो गत्वा तेनोभौ कुरुतः तेन कारणेन उभौ तादृशमेव कुरुतः एतादृशक्रमेणैव कुर्वन्ति इति उभौ नाम अनुष्ठाता एवञ्च अनुष्ठापकः उभौ अपि आचार्यः एवञ्च शिष्यः इति वर्तमाननिर्देशः न स पापं श्लोकं शृणोति सः पापं श्लोकं न शृणोति न कदापि पापसम्बन्धी श्लोकादिकं गाथाविशेषादिकं किमपि पापसम्बन्धी विचारादिकं पापसम्बन्धी विषयादिकं न शृणोति नाम स्पष्टरूपेण श्रद्धया उपनिषदा करोति चेत् तत्र विघ्नाः न आयान्ति इत्यर्थः विघ्नाः कथम् आयान्ति इति चेत् किमपि पापसम्बन्धि श्रवणादिकं भवति चेत् तदानीं प्रतिबन्धितं भवति न कर्तुं शक्नोति अग्रे सर्तुमपि न शक्नोति मध्येपि कदाचित् विच्छिन्नं भवति विच्छिन्नमभूत् चेत् पुनः कर्म आरम्भात् नूतनम् आरब्धव्यं भवति अग्रे कदा प्रायश्चित्तादिकं सर्वं कृत्वा अनन्तरं पुनरनुष्ठानादिकं कर्तव्यं भवति यदि श्रद्धया उपनिषदा विद्यया करोति ज्ञात्वा करोति सम्यक् करोति योजनाबद्धं करोति तदानीं विघ्नाः न भवन्त्येव अतः सः पापं श्लोकं न शृणोति मध्ये कदापि तत्प्रतिबन्धक पाप शब्दादिकमपि न शृणोति इत्यर्थः इतिवत् पुनः पापं श्लोकं शृणोति इतिवत् अर्थवादमात्रम् एतत् केवलं स्तुतिरूपमेव न स पापं यदेव विद्यया करोति इत्यस्ति ज्ञात्वा करोति इत्यस्ति एवञ्च ज्ञात्वा स्पष्टरूपेण अङ्गभावं विज्ञाय करोति तर्हि एव खलु फलप्रापकं भवति तर्हि अङ्गभावः अस्ति चेदेव खलु भवितुमर्हति एवञ्चेत् तत् प्रापकं न भवति इति खलु भवति इति चेत् न एतत् अर्थवादमात्रं नाम केवलं स्तुतिः विद्यया करोति इत्यादिकम् अस्ति वाक्यं परन्तु तद्वाक्यं तस्य कर्मणः केवलं स्तुतिं करोति अर्थवादवाक्यं तत् तस्मात् किमपि प्रयोजनं नास्ति नाम कोऽर्थः एतत् नियमितं न भवति इत्यर्थः अङ्गानुष्ठानम् उद्गीतोपासनम् राद्धां एतत् विधिवत् कर्तव्यम् इत्येवं रूपेण एव भवति राद्धां तस्तु अर्थवादमात्रं स्यात् इति कस्य वाक्यस्य यत् न स पापं श्लोकं शृणोति इतिवत् अर्थवादवाक्यं न स पापं श्लोकं शृणोति इति उच्यते पापं श्लोकं न शृणोति इति भवति वा तत्तु भवत्येव तत् किमर्थम् उच्यते इति चेत् तत्तु केवलं तत्कर्मणः स्तुतिं कर्तुं नाम नाम किं भवति यः एतस्य अनुष्ठानं करोति तत्कृते पापश्रवणं न भवति इत्युच्यते ओ पापश्रवणं न भवति वा तर्हि अहं करोमि इत्येवं रूपेण सः तत्तादृशस्तुतिवाक्यं श्रुत्वा तत्र प्रवृत्तो भवति अर्थवादवादादीनां वादवाक्यादीनां किमर्थं किं प्रयोजनम् इति चेत् तत् स्तुत्या एते शीघ्रं प्रवृत्ताः भवन्ति अतः स्तुतिवादवाक्यम् एवं न स पापं श्लोकं शृणोति इति वाक्यं यथा स्तुतिरूपं तथा
यदेव विद्यया करोति तदेव वीर्यवत्तरं भवति इत्याकारकं वाक्यमपि केवलं स्तुतिमात्रम् इत्येवं रूपेण पूर्वपक्षिणाम् अभिप्रायम् उपादाय उपपादयति। राद्धान्तस्तु यदेव विद्यया करोति तदेव वीर्यवत्तरं करोति इति अर्थवादवाक्यं न भवितुमर्हति। तत्तु स्पष्टरूपेण तद् अर्थस्य तदनुष्ठानस्य वीर्यवत्तरत्वप्रतिपादकमेव। अंगं स्पष्टरीत्या योग्यरीत्या अनुष्ठितं भवति चेत् तस्मात् प्राप्यमाणं फलं वस्तुतः प्रबलं भवति, नाम प्रधानं भवति, योग्यं भवति, पूर्णञ्च भवति। अतः स्पष्टेति इति विद्यायाः क्रतुवीर्यवत्तरत्वञ्च साक्षात् साधनभावः अवगम्यते। क्रतोः वीर्यवत्तरत्वं कस्मात् भवति? ज्ञात्वा क्रियते चेत्, विद्यया श्रद्धया उपनिषदा भवति चेत् तत् तस्य साक्षादेव साधनभावः अस्ति, तस्य केवलं स्तुतिभावः नास्ति, अर्थवादवाक्यं नास्ति, तदपि साधनमेव भवति। विद्यया कर्तव्यं, श्रद्धया कर्तव्यं, एवञ्च उपनिषदा कर्तव्यम् इत्याकारकमपि विधायकमेव, मुख्यमेव, साधनरूपमेव इत्यर्थः। साधनभावः अवगम्यते। एवं फलसाधनतया अवगता विद्या किमाश्रित्य फलं करोति इत्यपेक्षायां फलसाधनत्वेन रूपेण भवति। एतद् विद्यया करोति इत्याकारकं, श्रद्धया करोति इत्याकारकम्, एवञ्च उपनिषदा करोति इत्याकारकं। श्रद्धया विद्यया करोति इत्याकारकं किमाश्रित्य फलस्य कृते साधनं भवति इति चेत् ओम् इत्येतदक्षरमुद्गीतमुपासीत इति उद्गीतोपासनमाश्रित्य तत् फलप्रापकं भवति। नाम यदि ओङ्कारं प्रणवः तस्य उपासनम् उद्गानरूपेण उपासनं तत् विद्यया श्रद्धया उपनिषदा च करोति। प्रणवस्य उपासनं साधारणं नास्ति, प्रणवस्य उपासनं ज्ञात्वा करोति। नाम कोऽयं प्रणवः, प्रणवस्य के भागाः वर्तन्ते, प्रकारः कः वर्तते, कस्य कोऽर्थः, तत्र अङ्गाङ्गिभावः कीदृशः, तत्र अनुसन्धानं मुख्यरूपेण कस्य, अङ्गानुसन्धानं कथं, वैशिष्ट्यं कीदृशम्, एतत् सर्वमपि साङ्गोपाङ्गं विज्ञाय उद्गानपुरस्सरं तस्य अनुसन्धानं कस्य, परमपुरुषस्य परमात्मनः उपासनं, तदेव खलु उद्गीतोपासनं। तदुद्गीतोपासनं विद्यया करोति, ज्ञात्वा करोति, ज्ञानपुरस्सरं करोति, श्रद्धया करोति, श्रद्धापूर्वकं करोति, एवं उपनिषदा करोति। उपनिषदि यथा प्रोक्तं सार्धत्रिमात्रकम् इदमुद्गीतं तस्य उद्गानं, तत्र च अकारः उकारः मकारः एवञ्च नादः इत्येतेषाञ्च सर्वेषाञ्च गानं भवेत्। तद्गानं कीदृशं भवेदित्येवं रूपेण पूर्वाचार्यैः अस्मत्कृते उपदिष्टं तत्क्रममेव अनुसृत्य करोति। तदानीं तु अंगोपासनं यावत् बलिष्ठं भवति तावत् अंगिनः फलमपि बलिष्ठं भवति। अंगेनापि किमपि फलान्तरं वर्तते चेत् तदपि प्राप्तं भवति। अतः एतस्य उद्गीतोपासनस्य अंगत्वं वर्तते। अंगत्वमस्ति इति कृत्वा अंगिनः यत् फलं तद् अंगस्यापि इति तदपि भवति, परन्तु अंगस्य तस्य अनुसन्धानेन यत् पृथक् फलं ब्रह्मविद्यात्वेन रूपेण उपादाय उपदिष्टं तस्य कृते अनेन विरोधो न स्यात्।
तदपि भवत्येव। यथा प्रधानफलेन सह अंगफलादिकं पृथग्रूपेण कार्यादिषु अस्माभिः प्राप्तं भवति, तथा अंगफलमेव अत्र प्रधानरूपेण मुख्यरूपेण ब्रह्मप्राप्तिरूपेण अवाप्तं भवति। अतः तस्य तु विरोधो न स्यादेव। अतः स्पष्टयन्ति अत्र, पश्यन्तु, किमाश्रित्य फलं करोति इत्यपेक्षायाम् ओमित्येतदक्षरमुद्गीतमुपासीत इति उद्गीतमाश्रित्य फलं कुर्यात्। विद्या, उपनिषत् एवञ्च श्रद्धा एतत्त्रयमपि फलं प्रापयति मुख्यरूपेणैव। यतोहि साधनं तत्। कमाश्रित्य फलं प्रापयति इति चेत् उद्गीतमाश्रित्य फलं प्रापयति। नाम अङ्गरूपेण प्रोक्तं यत् ओमित्येतदक्षरम् उद्गीतम् इति, तस्तमाश्रित्यैव एतत् कुर्यात्। क्रत्वङ्गभूत उद्गीताश्रयत्वमात्रं प्रतीयते। क्रतोः अङ्गभूतं यत् उद्गीतं वर्तते तमेव आश्रित्य एतत् फलं प्रापयति विद्या। तदाश्रयत्वमात्रं प्रतीयते। अतः फलान्तरसाधनतया अवगतस्य कृत्वङ्गभावो नोपपद्यते। फलान्तरसाधनत्वेन रूपेण अन्यफलसाधनत्वेन रूपेण अवगतस्य तस्य कृत्वङ्गभावः, क्रतोः अङ्गत्वेन रूपेण भावः कस्य? विद्यायाः, वेदनस्य इत्यर्थः। नोपपद्यते इति गोदोहनादितुल्यतया उपादान अनियमः सिद्ध्यत्येव। नाम गोदोहनादिवत् एतस्यापि उपादानं मिथ्याकारकं ग्रहणं मिथ्याकारकं न भवति इत्येतदपि सिद्ध्यत्येव। तत् नियमरूपेण अनुसन्धेयम् इति न भवति। अतः उद्गीतोपासनं गोदोहनादिवत् इत्यर्थः। अङ्गपदं खलु, अङ्गक्रमः खलु, अतः इत्यर्थः। कस्य कृते? क्रतोः कृते। तत्कृते पुनः स्पष्टयति। तत्र न स पापं श्लोकं शृणोति इतिवत् अर्थवादमात्रमित्युक्तं खलु। तत् कुत्र भवति इति चेत् प्रसङ्गमपि उद्धृत्य दर्शयति। यस्य पर्णमयी जुहुर्भवति न स पापं श्लोकं शृणोति। यज्ञः, तत्र होमः इति चेत् हविषः अग्नौ प्रक्षेपणं, हविर्रूपेण विद्यमानस्य घृतस्य अग्नौ स्वाहान्तत्वेन रूपेण अर्पणं भवेत्। तदर्पणं हस्तेन कर्तुं न शक्नोति, अतः दर्वीं स्वीकरोति। दर्वी इत्येवं रूपेण यदा भवति तदानीं जुहुः, नाम तत्र सृक्स्रुवः इत्येवं रूपेण भवति खलु, तयोः स्वीकारः भवेत्, तद्वारा एव भवेत्। तत् कीदृशं भवेत्? लोहादिमयमपि भवितुमर्हति, अन्यान्येनापि आरचितं भवेत्। तत्तु न, तत् पर्णमयी जुहुः। पर्णः, पत्रं, पत्रमयं यद्वर्तते, पत्रमयं यत् जुहुः सृक्स्रुवरूपेण विद्यमानं तदुपादायैव होमं कुर्यात्। किमर्थं? तदानीं तु न स पापं शृणोति। तस्य कृते कदापि यज्ञादि अनुष्ठानसन्दर्भे, उपासनसन्दर्भे, शुभकार्य अनुष्ठानसन्दर्भे पापश्रवणं न भवति। ये केचन इतस्ततः आगत्य किमपि पापशब्दादि उच्चारणादिकं न कुर्युः, निन्दाप्रवचनादिकं न कुर्युः, एवञ्च प्रतिबन्धकं किमपि पापवचनादिकम् आनाय्य न श्रावयेयुः। वदामः अपि लोके कदाचित्, किमिति? मया पूर्वजन्मनि किमपि पापं कृतं स्यात्, अतः यदा यदा अहं सत्कार्यं कर्तुं प्रवृत्तो भवामि तदा तदा एवं रूपेण
वेदनादिश्रवणादिकं भवति। ये केचन शुद्धाः शुद्धान्तःकरणाः उपासकाः भगवदनुग्रहभाजः वर्तन्ते, तत्तादृशाः यदा अनुष्ठानं कुर्वन्ति तदानीं तेषां कृते प्रतिबन्धः एव न भवति। नाम ते तत्तादृशमेव स्थानं चित्वा तत्रैव अनुष्ठानादिकं कुर्वन्ति, तत्र तेषां कृते पापश्रवणमेव न भवति। अत एव शान्त स्पष्ट उत्तम स्थानस्य चयनं कृत्वा एव उपासनादिकम् अनुष्ठानादिकं कुर्वन्ति। मन्दिरादिषु पापश्रवणादिकं न भवति। वनप्रान्ते तत्रत्य वनीय कुटीरादिषु तत्तादृशश्रवणादिकं न भवति। योग्यं स्थानं खलु। अतः मठमन्दिरादिकं तीर्थक्षेत्रादिकं तत्स्थानं नदीतीरादिकं तदेव उपादाय अनुष्ठानं कुर्वन्ति। अतः पापश्रवणं तु तत्र अत्यल्पं भवति अथवा कदाचित् न भवत्येव। अतः वदन्ति तत् कथम् इति चेत् तदानीं वदति अत्र मध्ये होमसन्दर्भेपि पर्णमयी जुहुः भवेत्। पर्णमयं नाम यज्ञीयकाष्ठादिना निर्मितसृक्षुवादिकं भवेत्। पर्णवत् काष्ठम् इत्यर्थः। पर्णमयी इत्येव उक्तत्वात् बहुत्र तु गृह्यप्रयोगादिषु बहुत्र इदानीं विद्यमानरीत्या गृह्यप्रयोगादिषु पर्णमयी इत्युक्तत्वात् पर्णेनैव निर्मितं जुहुः सृक्षुवादिकं भवेत् इति कृत्वा अत्र श्राद्धादिषु वा भवेत् 15 संस्कारादिकं नामकरणम् अन्नप्राशनम् एवञ्च सीमन्तः तत्र विवाहः इत्यादिषु सृक्षुवस्य उपयोगं कुर्वन्ति। तत् पत्रेणैव विनिर्माय कुर्वन्ति। पत्रेण इति चेत् यज्ञीयकाष्ठपत्रेण इति चेत् तत्र पलाशपत्रं वर्तते, तत्पत्रमेव उपादाय सृक्षुवरूपेण विनिर्माय तस्मादेव होमादिकं कुर्वन्ति। परन्तु लघुरूपेण विद्यमान यज्ञकुण्डादिकं भवति, तत् स्थण्डिलं भवति, तत्र तु तेन कर्तुं शक्यते। परन्तु यत्र बहुदिनसाध्यमहायज्ञादिकं भवति, आहुत्यादिकमपि अधिकं भवति, तत्र तु पर्णेन कर्तुं न शक्यते। पर्णवत् काष्ठं यद्वर्तते तेन विनिर्माय कुर्वन्ति। अतः यज्ञीयकाष्ठादिकं यद्वर्तते तद्वारा निर्मितसृक्षुवादिकमेव उपयुज्य कुर्वन्ति। तद्विना लोहमयादिना न कर्तव्यम्। यस्य पर्णमयी जुहुर्भवति न स पापं शृणोति। पर्णमयं विहाय अन्यत् किमपि उपयुज्य कुर्वन्ति चेत् तदानीं तु पापश्रवणं तु अवश्यं भवत्येव। एतत् किमर्थं प्रोक्तम् इति चेत् लोहादिमयं किमपि उपयुज्य न कुर्युः इति पर्णमयजुहुः नाम सृक्षुवादि उपयोगे तत्र श्रैष्ठ्यं सम्पादयितुं प्रोक्तं। तत् किमर्थम् उच्यते? अर्थवादवाक्यं नाम स्तुतिवाक्यं, तद् उत्तमम् इति दर्शयितुं प्रोक्तं वाक्यं। यथा पर्णमयी जुहुर्भवति इत्याकारकं स्तुतिवाक्यं भवति, तथा यदेव विद्यया करोति तदेव वीर्यवत्तरं भवति इत्याकारकं वाक्यमपि स्तुतिवाक्यम् इत्युच्यते चेत् एतत् स्तुतिवाक्यं न, विद्या इत्याकारकम् अङ्गभूतं भवति, साधनभूतं भवति, साधनभावः एतस्य वर्तते। अतः साधनभावं विरोध्य वक्तुम् अत्र न शक्यते इत्यभिप्रायः। अङ्गेषु उद्गीतादिषु आश्रितानाम् उपासनानां यथाश्रयभावः पर्णमयी जुहुर्भवति इत्यत्र तु पर्णतायाः जुहुसम्बन्धात् प्राक् अपापश्लोकश्रवणं प्रति साक्षात् साधनभावो न श्रूयते। जुहुसम्बन्धात् प्राक् पर्णतायाः पापभिन्न अपापश्रवणम् इत्याकारकं तु नास्ति। यदा जुहुसम्बन्धः भवति तदानीमेव अपापश्रवणं भवति, पापश्लोकश्रवणं न भवति इत्यर्थः, अपापश्रवणं भवति इत्यर्थः इति।
ಪರಿಣತಾ ಸಂಬಂಧಿ ಪುರುಷ ಸಂಬಂಧ ಮಾತ್ರ ಶ್ರುತಂ ಪರಿಣತಾ ಸಂಬಂಧಿ ಪುರುಷ ಸಂಬಂಧ ಮಾತ್ರ ಶ್ರುತಂ ತತ್ತು ಪರಿಣಮಯೀ ಜುಹುಹು ಇತಿ ಶ್ರುತ್ಯೈವ ಪ್ರಥಮಾವಗತ ಶ್ರುತ್ಯಂಗ ಭಾವಂ ನ ನಿರುಣದ್ಧೀತಿ ಅರ್ಥವಾದ ಮಾತ್ರಂ ಇತ್ಯರ್ಥಃ ತತ್ತದು ಅರ್ಥವಾದಂ ಕಿಮರ್ಥಂ ಪ್ರೋಕ್ತಂ ಇತಿ ಚೇತ್ ತತ್ರ ಯಸ್ಯ ಪರಿಣಮಯೀ ಜುಹುರ್ಭವತಿ ಇತಿ ಪ್ರಥಮಂ ಪ್ರೋಕ್ತಂ ಪರಿಣಮಯೀ ಜುಹುರ್ಭವತಿ ಇತ್ಯುಕ್ತಂ ನಾಮ ಜುಹುಃ ಪರಿಣಮಯಮೇವ ಭವೇತ್ ಇತ್ಯರ್ಥಃ ನ ಸ ಪಾಪಂ ಶ್ಲೋಕಂ ಶೃಣೋತಿ ಇತ್ಯಾಕಾರಕಂ ತು ಅಗ್ರೆ ಉಚ್ಯತೆ ಪರಿಣತಾಯಾः ಸಂಬಂಧಾತ್ ಪ್ರಾಕ್ ಏತತ್ ನ ಪ್ರೋಕ್ತಂ ಅತಃ ಏತತ್ ತಸ್ಯ ಕೃತೆ ಅಂಗಭಾವಂ ನ ಪ್ರಾಪ್ನೋತಿ ನಾಮ ಅಪಾಪಶ್ರವಣಂ ಇತ್ಯಾಕಾರಕಂ ಪರಿಣಮಯೀ ಜುಹೋಃ ಅಂಗಭೂತಂ ಭವತಿ ಇತಿ ತು ನಾಸ್ತಿ ಅತಃ ಅಪಾಪಶ್ರವಣಂ ಇತ್ಯಾಕಾರಕಂ ತತ್ರ ಅರ್ಥವಾದಮಾತ್ರಂ ಇತಿ ಭವತಿ ಪರಂತು ಅತ್ರ ಯದೇವ ವಿದ್ಯೆಯಾ ಕರೋತಿ ತದೇವ ವೀರ್ಯವತ್ತರಂ ಭವತಿ ಇತ್ಯಾಕಾರಕವಾಕ್ಯೆ ವಿದ್ಯಾ ಇತ್ಯಾಕಾರಿಕ ಸಾಧನಭಾವಮೇವ ಪ್ರಾಪ್ನೋತಿ ಪೂರ್ವಮೇವ ಸಾಧನಭಾವಂ ಪ್ರಾಪ್ನೋತಿ ತಾದೃಶ ವಿದ್ಯೆಯಾ ಕೃತಮೇವ ಪ್ರಬಲಂ ಭವತಿ ಇತ್ಯೇವಂ ರೂಪೇಣ ಉಕ್ತತ್ವಾತ್ ತಾದೃಶ ಪ್ರಬಲ ಉತ್ತಮ ಫಲಪ್ರಾಪ್ತೌ ವಿದ್ಯಾಯಾಃ ತು ಅಂಗಭಾವಃ एव भवति अतः तत् तस्य कृते श्रुति अर्थवादरूपं तु न भवत्येव अतः यदेव विद्यया करोति इत्याकारकं वाक्यं यस्य परिणमयी जुहुर्भवति इत्यत्र यदुक्तम् अपापश्रवणम् इत्याकारकं तद्वत् अत्र अर्थवादमात्रं न भवति इत्यर्थः इति न निरुणद्धीति अर्थवादमात्रम् इति विशेषः सूत्रार्थस्तु अंगेषु उद्गीतादिषु आश्रितानाम् उपासनानां यथाश्रयभावः उद्गीतादिषु आश्रितानाम् उपासनानां यथाश्रयभावः उद्गीतादिवत् अंगभावः उद्गीतादिषु आश्रितानां विद्यया करोति विद्यया करोति उपनिषदा करोति श्रद्धया करोति इत्यादीनां तु उद्गीतादिवत् उद्गीतस्य यथा अंगभावः तद्वदेव विद्यया करोति इत्यादीनामपि अंगभावः एव वर्तते गोदोहनादिवत् तस्मिन् वाक्ये फलसम्बन्ध अश्रवणात् गोदोहनादिवत् तस्मिन् वाक्ये फलसम्बन्ध अश्रवणात् अंगभावः न विरुध्यते इत्यभिप्रायः तस्य कृते पृथक् फलं तु नास्ति गोदोहने तु पृथक् फलं वर्तते अतः अंगभावो नास्ति तस्य कृते अत्र तु पृथक् फलं नास्ति अतः अंगभावोऽपि वर्तते एव इत्यर्थः इति न विरुध्यते इत्यर्थः शिष्टेश्च शासन शिष्टेश्च चेत् शासनाच्च इत्यर्थः अनुशासनात् इत्यर्थः विधानाच्च इत्यर्थः शासनं विधानं किमिति अनुशासनं तमुद्गीतमुपासीत इति विधिरस्ति विधानादपि वर्तमाननिर्देशावगतफलसम्बन्धात् प्रागेव उद्गीतसम्बन्धः अवगतः उद्गीतसम्बन्धः इत्याकारकः पूर्वमेव अवगतः अतः तस्य तु अंगभावः एव वर्तते तस्य अंगभावेन विरोधो नास्ति कस्य कृते क्रतोः अंगभावेन विरोधो नास्ति अतः उपादान नियमः तस्य ग्रहणे उपादाने नियमः वर्तते इत्यर्थः इति उपादान अनियमः इत्यर्थः न एक दीर्घं तत्र भवेत् समाहारात् इतश्च होतृषधनाद्धैवापि दुरुद्गीतमनुसमाहरति इति उद्गीतवेदनहानौ अन्येन समाधानं ब्रुवति श्रुतिः वेदनस्य उपादाननियमं दर्शयति पश्यतु होतृषधनाद्धैवापि दुरुद्गीतमनुसमाहरति उद्गीतस्य वेदनं ज्ञानं नाम उद्गीतस्य प्रणवस्य उद्गानविषयक ज्ञानं विद्यया करोति इति खलु तत् अंगम् यत् वेदनहानौ वेदनं नास्ति चेत् किं भवति तत् उद्गीतं न भवति तत् दुरुद्गीतं भवति
दुरुद्गीतं भवति चेत् तत् फलं न प्रापयति। होतृषधनाद्धैवापि दुरुद्गीतमनुसमाहरति इति उद्गीतवेदनहानौ अन्येन समाधानं ब्रुवति श्रुतिः। उद्गीतं न भवति चेत् तत् दुरुद्गीतं भवति, दुरुद्गीतं भवति चेत् तत् दुरुद्गीतं फलं न प्रापयति। अतः विद्यया दुरुद्गीतं भवति चेत् दुरुद्गीतं न भवेत् चेत् किं भवेत्? उद्गीतं ज्ञात्वा एव गानं कुर्यात्, उद्गानं कुर्यात्। नाम उद्गीते प्रणवे कति अक्षराणि वर्तन्ते, कति मात्राः वर्तन्ते, नादः कीदृशः, एतत् सर्वमपि विज्ञायैव कुर्यात्। अविज्ञाय करोति चेत् तत् फलं न प्रापयति। अतः वेदनस्य उपादाननियमं दर्शयति। वेदनम् इत्याकारकं विद्यया करोति इत्याकारकं यद्वर्तते तत् तस्य कृते अङ्गमेव भवति, उपादाने नियमं दर्शयति। दुरुद्गीतवेदनहीनम् उद्गीतम्। उद्गीतम् इति चेत् किम् इति चेत् दुरुद्गीतवेदनहीनं, दुरुद्गीतज्ञानं यद्वर्तते तत् रहितं भवति चेत् उद्गानं भवति। तत्रापि उपादाननियमो वा? न उपादाननियमं दर्शयति। कस्य? वेदनस्य। वेदनस्य उपादाननियमम्, उद्गीतस्य उपादान अनियमम् इत्यर्थः। कुत्र? कृत्वङ्गत्वेन उपादान अनियमम्, एतद् उपासनाङ्गत्वेन तु तस्य नियमत्वमेव इत्यर्थः इति वेदनस्य इत्यर्थः इति। गुणसाधारण्यश्रुतेश्च इतश्च उपादाननियमः अवगम्यते। कस्य? वेदनस्य उपादाननियमः अवगम्यते। प्रणवगुणत्वेन अवगतस्य उपासनस्य साधारण्यं श्रूयते। तेनेयं त्रयी विद्या वर्तते। आश्रयेत्योमिति शंसत्योमित्युद्गायति। पश्यन्तु, इयं त्रयी विद्या वर्तते। त्रयी विद्या इति चेत् वेदविद्या। त्रयी नाम वेदः। ऋग्यजुस्सामरूपेण त्रयी एषा विद्या इति कृत्वा त्रयी विद्या। तेन इयं त्रयी विद्या वर्तते। आश्रयेत्, ओमिति शंसति, ओमिति उद्गायति। ओमित्येवं रूपेण उक्त्वैव आश्रयणं करोति, स्वीकारं करोति। शंसनं नाम कथनं, कथनमपि ओमित्येव। कदाचित् भवान् किमपि वक्ति चेत् तदानीमपि ओङ्कारेणैव वक्ति। अहं भवता उक्तम् अङ्गीकरोमि चेत् तदानीमपि अहम् ओम् इत्येव वदामि। एवञ्च यज्ञादौ यदा गानं कर्तव्यं तदानीमपि ओङ्कारेणैव गानम्। अतः ओमित्येव उद्गायति इत्यर्थः इति तेन इति प्रकृतपरामर्शात् सोपासन एव प्रणवः सर्वत्र सञ्चरति। सोपासन एव प्रणवः सर्वत्र सञ्चरति। अतः प्रणवसहभावनियमदर्शनात् उपादाननियमः प्रणवेन सहभावः एतस्य वर्तते। कस्य? विद्यया इत्यस्य, विद्यायाः ज्ञानस्य इत्यर्थः। विद्यया, श्रद्धया, उपनिषदा इत्येतेषां च त्रयाणामपि उपादान नियमः एव अङ्गत्वेन रूपेण आश्रयत्वस्य विद्यमानत्वात्। न वा उपादात् तत्सहभाव अश्रुतेः इति पुनः आक्षेपः। न वा उपादाननियमः तत्सहभाव अश्रुतेः उद्गीताद्यङ्गभावाः कृत्वङ्गभावः श्रुतेः इत्यर्थः। कृत्वङ्गभावो हि सहभावः। पश्यन्तु, विद्यया करोति, श्रद्धया, उपनिषदा इति तु क्रतोः अङ्गं न भवति, उद्गीतस्य अङ्गं भवति। अतः उद्गीतस्य क्रतोः अङ्गभावस्य अविद्यमानत्वात् एतस्यापि अङ्गभावो न भवति इति किमर्थं न वक्तुं शक्यते?
इति चेत् तदेव अस्ति। नवा उपादाननियमः कुतः अङ्गभावाः कर्त्वङ्गभावः श्रुतेः। उद्गीताद्यङ्गभावः अस्ति, एवञ्च उद्गीताद्यङ्गभावो अस्ति, परन्तु क्रतोः कृतेः अङ्गभावः नास्ति। क्रतोः कृते तु अङ्गं तु उद्गीतमेव। विद्या इत्यादिकं तु कस्य अङ्गं भवति? उद्गीतस्य अङ्गं भवति। क्रतोः अङ्गं न भवत्येव। कर्त्वङ्गभावो हि सहभावः। यदेव विद्यया करोति तदेव वीर्यवत्तरम् इति वीर्यवत्तरत्वसाधनतया अवगतायाः विद्यायाः कृत्वङ्गतया विनियोग असम्भवात्। पश्यन्तु, वीर्यवत्तरत्वं यदेव करोति इति उद्गीते एव अन्वेति। क्रतोः अङ्गत्वं तस्य न भवति। कृत्वङ्गतया विनियोग असम्भवात्। उद्गीतस्य कृते अङ्गत्वेन रूपेण यत् विनियुक्तं तत् क्रतोः अङ्गं न भवति। यद्यपि क्रतोः अङ्गभूत उद्गीतस्यैव अङ्गं विद्या, क्रतोः अङ्गभूत उद्गीतस्यैव अङ्गभूता श्रद्धा, क्रतोः अङ्गभूत उद्गीतस्यैव अङ्गभूता उपनिषत्, तथापि क्रतोः अङ्गं तु न भवति। यत् विनियोग कुतः इति चेत् क्रतोः कृते विनियोगो न भवति। विनियोगस्तु उद्गीतस्य कृते एव भवति। उद्गीते एव श्रद्धायाः विद्यायाः विनियोगः, न तु क्रतौ विनियोगः। क्रतौ विनियोगाभावात् क्रतोः अङ्गं न भवति। उद्गीते एव विनियोगस्य उद्गीते एव विनियोगात् उद्गीतस्यैव अङ्गं भवति इत्यर्थः। अतः स्पष्टयन्ति कृत्वङ्गतायाः विनियोगासम्भवात् तदङ्गभावो हि न श्रूयते। नाम क्रतोः अङ्गभावः न श्रूयते। यत्र साक्षात् फलसाधनत्वं प्रतिपाद्यते तत्र फलसाधनत्वं प्रथमं प्रतीयते। यत्र साक्षात् फलं प्रतिसाधनं भवति तत्र तु साक्षादेव फलसाधनत्वं प्रतीयते। तस्य कृत्वङ्गतया विनियोगः न सम्भवति इत्यभिप्रायः। अतः तस्य तु क्रतोः अङ्गत्वेन रूपेण विनियोगः न सम्भवति इत्यभिप्रायः। दर्शनाच्च एवं विद्ध वै ब्रह्मा यज्ञं यजमानं सर्वांश्च ऋत्विजो अभिरक्षति। एवं विद्ध वै ब्रह्मा, एवं रूपेण ज्ञात्वा यः ब्रह्मा भवति, ज्ञात्वा यः यज्ञम् अनुतिष्ठति, ज्ञात्वा यः यजमानो भवति, एतत् सर्वमपि ज्ञात्वा सर्वांश्च ऋत्विजः, यः ज्ञात्वा अनुष्ठानं करोति, ज्ञात्वा ब्रह्मा भवति, ज्ञात्वा यजमानो भवति, ज्ञात्वा ऋत्विक् भवति, तं सा विद्या एव अभिरक्षति, ज्ञानमेव अभिरक्षति। इदानीमेव वयमपि लोके वदामः खलु, यः जानाति सः रक्षितो भवति। केन रक्षितो भवति? ज्ञानेनैव रक्षितो भवति। सः अभिरक्षितो भवति, सः अभिरक्षति इति ब्रह्मणो वेदनेन यज्ञस्य यजमानस्य तस्य वेदनेन यज्ञस्य यजमानस्य ऋत्विजाञ्च रक्षणं ब्रुवन्ति श्रुतिः अन्येषां वेदनाभावं दर्शयति। अन्येषां वेदनाभावं अन्येषाञ्च ज्ञान अभावं दर्शयति। तच्च उद्गीतोपासनस्य अनङ्गत्वे सत्येव उपपद्यते। अतः उद्गीतोपासनम् इत्याकारकं तु यद्वर्तते तस्य अनङ्गत्वे सत्येव उपपद्यते, अङ्गत्वे तु न उपपद्यते। अतश्च उपादान अनियमः। अतः एतेषां तु उपादान अनियमः, ग्रहणे नियमो नास्ति। नाम उद्गीतोपासनस्य अङ्गरूपेण प्रोक्तस्य क्रतोः अङ्गत्वेन रूपेण उपादान नियमः न भवति, अपि तु ब्रह्मप्राप्तिरूपफलस्य कृते तु एतस्य साधनरूपेणैव ग्रहणं भवति। एवं तदङ्गभूत विद्या इत्यादीनां तु क्रतोः अङ्गत्वेन रूपेण उपादान नियमः नास्ति। विद्या श्रद्धा उपनिषत् इत्यादीनां च त्रयाणामपि केवलम्
उद्गीते एव अङ्गरूपत्वेन रूपेण ग्रहणं न तु तत्र उपासनस्य कृते न तु क्रतोः अङ्गत्वेन रूपेण ग्रहणम् इत्यभिप्रायः इति यथाश्रयभावाधिकरणम् षट्सूत्रात्मकम् इदं यथाश्रयभावाधिकरणं सम्पूर्णम् इति श्रीभगवद्रामानुजविरचिते वेदान्तदीपे तृतीयस्याध्यायस्य तृतीयः पादः। ॐ अस्मद्गुरुपरम्परायै नमो नमः। अथ चतुर्थः अङ्गपादः पुरुषार्थाधिकरणम्।